इयम् आकाशवाणी देहली। अद्य संस्कृतवार्तायां वैदिकवाङ्मये मानवमूल्यानि इति विषयः। वार्ताकारः प्रोफेसर रामानुज उपाध्यायः। सृष्टौ या सर्गरूपा जगदवनविधौ पालने या चरौद्री संहारे चापि यस्या जगदिदमखिलं क्रीडनं या पराख्या पश्यन्ति मध्यमाथो तदनु भगवती वैखरी वर्णरूपा सास्मद्वाचं प्रसन्ना विधिहरिगिरिशा राधितालङ्करोतु योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अस्मिन् जगतीतले समुत्पन्नेषु विविधेषु जीवेषु मनुष्यः प्रशस्यतमः, यतः एष एव स्वजीवने लौकिकीं पारलौकिकीं च उन्नतिं सर्वतो भावेन कर्तुं समर्थः। अतएव भगवान् वदति न हि मानुषात् श्रेष्ठतरं हि किञ्चित्, परञ्च अत्र इदमप्यवधेयं यत् न केवलं जरायुजयोनौ जन्मना हस्तपादादि अंगैः समन्वितश्च चेतनावान् मनुष्यः, अपितु मनुष्ये अन्तर्निहित मानवताधायकाः केचन गुणविशेषाः भवन्ति, येन च सर्वतो भावेन मनुष्यत्वं सम्पादयन्ति। एते च गुणविशेषा एव साम्प्रतं मूल्यपदेन उच्यन्ते। अतएव भगवान् वेदः वदति मनुर्भव जनया दैव्यं जनम्, अर्थात दैव्यं जनं जनय। वस्तुतः इदमेव जीवनमूल्यस्य बीजम्। अनेन इदमायाति यत् सर्वतो भावेन विकसितमानवजीवनाय यानि यानि आवश्यकानि दिव्यतत्त्वानि सन्ति तानि एव जीवनमूल्यपदेन व्यवहृतानि भवन्ति। इदञ्च सत्यं मूल्यं कस्यापि व्यक्तेः मूलगुणत्वेन बोध्यते। इदञ्च अमूर्तं तिष्ठति, जनानाम् आचरणेन मूर्तरूपं गृह्णाति। मूल्यैरेव व्यक्तिनिर्माणं, परिवारनिर्माणं, समाजनिर्माणम् एवं सोपानपरम्परया राष्ट्रनिर्माणं भवति। एभिरेव मूल्यैः विश्वस्मिन् विश्वे मानवतायाः स्वरूपं समायाति। वस्तुतः शिक्षायाः मुख्यं प्रयोजनं मूल्यानां विकास एव, परञ्च कस्य विकासो जायते इति अनुभूयते एव अस्माभिः अनुदिनं। जीवनमूल्यानि तानि एव अनुपमतत्त्वानि सन्ति यैश्च मनुष्याणां मूल्ये, प्रतिष्ठायां, यशसि च अनुदिनं वृद्धिर्जायते। एतानि तत्त्वानि मानवाधायकानि अथ च विश्वकल्याणस्य मेरुदण्डभूतानि सन्ति। साम्प्रतं जीवनमूल्यानां भावम् अभिलक्ष्य सर्वाणि राष्ट्राणि चिन्तितानि सन्ति। एकस्वरेण महता प्रयत्नेन च विविधाः कार्यक्रमाः, सम्मेलनानि च तत्तद्देशेषु समायोज्यन्ते। विविधेषु शिक्षालयेषु पाठ्यक्रमानुरोधेन एषां मूल्यानां शिक्षणं भवति। परञ्च इदं सर्वथा सत्यं यत् जीवनमूल्यानां केवलम् उपदेशेन रक्षणं कथमपि सम्भवं नास्ति। एतदर्थं तु सर्वतः प्राक् स्वस्मिन् जीवने आचरणम् अपेक्षते। आचरणेनैव मूल्यानि आयान्ति। अतएव अस्माकं महर्षिभिः जीवनमूल्यं धर्मपदेन व्यवहृतं। सत्यं, दया,
अहिंसादि मूल्यानां सम्बन्धः आचरणेनैव अस्ति, न तु उपदेशेन। अतएव आचार्यमनुः ब्रवीति यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। शिक्षालयेषु गुरोः उपदेशस्य अपेक्षा तस्य आचरणस्य महान् प्रभावो छात्रेषु भवति। अतएव अस्माकं संस्कृते प्राच्यगुरवः स्वशिष्यं कथयन्ति यत् यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि, यानि अनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि। अत्र गुरोः उपदेशः किं जीवनमूल्यं नास्ति? विचार्यताम्। एतेन इदं सिद्धं भवति यत् अस्माकं वेद शास्त्रेतिहास पुराण काव्यादि ग्रन्थेषु पुंसां धर्मत्वेन यस्य च विधानं वर्तते तदेव जीवनमूल्यम् इति सिद्धान्तः। अत्र जिज्ञासते यत् तानि कानि जीवनमूल्यभूतानि तत्त्वानि सन्ति? तत्र लौकिक पारलौकिक भेदेन उभयथापि स्वजीवनोत्कर्षाय मूल्यानाम् उपदेशः धर्मपदेन आचार्यमनुना प्रवर्तितः। धृतिः क्षमा दमोस्तेयं शौचमिन्द्रियनिग्रहः धीर्विद्या सत्यमक्रोधो दशकं धर्मलक्षणम्। एवं मित्राणि, अतः सर्वासां समस्यानां निवारणाय एव जीवनमूल्यानाम् उपदेशः अस्माकं महर्षिभिः वैदिकवाङ्मये प्रोक्तम्। मातृदेवो भव पितृदेवो भव। मित्राणि, अस्मिन् वाङ्मये अनन्तानि जीवनमूल्यानि सङ्कीर्तितानि सन्ति। किमहं ब्रवीमि? नायं तादृशः कालः प्रदत्तेषु जीवनमूल्येषु यदि पञ्चशः अपि आचरणे समायान्ति तर्हि नूनमेव राष्ट्रे मानवतायाः रक्षणं भविष्यति। अनेनैव हेतुना आचार्यमनुना उक्तम् अहिंसा सत्यमस्तेयं शौचमिन्द्रियनिग्रहः एतं सामासिकं धर्मं चातुर्वर्ण्यं ब्रवीन् मनुः। मानवतायाः मूलपरिचायिका अहिंसा अस्ति। अस्माकं राष्ट्राय आचरणसंविधानतया इयं राजते। गौतमबुद्धेन जगत्कल्याणाय एव अहिंसाव्रतं समाश्रितम्। अत्र इदमप्यवगन्तव्यं यत् केवलं परिहननमेव नास्ति हिंसा, इयं तु कायहिंसा, वाक् पारुष्यं वाक्हिंसा, मनसा अन्येषाम् अनिष्टेच्छा मनोहिंसा। एतानि सर्वाणि अपि हिंसाकोटौ समायान्ति। अतः एतानि सर्वथा त्याज्यानि। अतएव प्रकारान्तरेण महर्षिव्यासेन उदीरितं श्रूयतां सर्वधर्मस्वं श्रुत्वा चाप्यवधार्यताम् आत्मनः प्रतिकूलानि परेषां न समाचरेत्। अस्मिन्नेव क्रमे अस्ति यस्यापि महन् महत्त्वम् अस्ति। अर्थात् परद्रव्येषु सर्वथा निःस्पृहा विवेकवान् पुरुषः सदा एव परद्रव्यस्पृहां परिहाय अस्तेयव्रतं निषेवते। चेतसि लोभवृत्ति समुदितेषु सति परद्रव्यस्पृहा उदेति। अतएव भगवती श्रुतिः मा गृधः कस्य स्विद्धनम् इति उपदिशति। प्रतीयते सम्प्रति मानवतायां दानवतायाः एव प्राबल्यं जातं। सदाचारादीनां दमनं हिंसा युद्ध वध प्रवञ्चनादीनां दृश्यं विस्तरेण दृश्यते। अनैतिकाचरण भ्रष्टाचारादयो अतिशेरते। सर्वे धर्माः उपदेष्टारश्च मनुष्यान् सम्मार्गोन्मुखान् कुर्वन्ति। तथापि स्वार्थान्धाः वित्तान्धाः कुमार्गान् आश्रयन्ते। पुनरपि महाभारतस्य मूलमन्त्रं यतो धर्मस्ततो जयः इत्यङ्गीकृत्य विश्वासदार्ढ्येन मूल्यानाम् अनुपालनं कर्तव्यं। विजयस्तु नूतनमेव। अतएव एतेषां जीवनमूल्यानाम् अभावे एव परस्परं जनेषु द्रोहादयो दोषा उत्पद्यन्ते। एतदर्थम् आम्नाये मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे। अस्तु तावत्। इदानीं भवद्भिः इयं वार्ता श्रुता। वैदिकवाङ्मये मानवमूल्यानि। वार्ताकारः आसन् प्रोफेसर् रामानुज उपाध्यायः। इदानीम् एष कार्यक्रमः अत्रैव सम्पन्नताम् एति।